आख्ये शुभकर्मणि महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिका स्वरूपिणी श्री विद्या महाराज्ञी रश्मि विद्या प्रीत्यर्थं अश्वमेधादि सर्वक्रतु शतक्रतु संपूर्ण सकलफल सिद्ध्यर्थं आश्रमे संकल्पित रुधिरदान महोत्सव अंतर्गत रक्त स्वीकृत देहे भगवत कृपा दृष्टि प्रसरण द्वारा संपूर्ण आयुरारोग्यता प्राप्त्यर्थं संभवित अवकाशेन यथाभाग्यं मत्कृतः रक्तदान पूजनं अहं कर्म करिष्ये।